सर्प स्तोत्र। विष्णुलोके च ये सर्पा वासुकी प्रमुखाश्रये नमस्तुतेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। रुद्रलोके च ये सर्पा तक्षकः प्रमुखस्तथा नमोस्तुतेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। ब्रह्मलोकेषु ये सर्पा शेषनागपरोगमः नमोस्तुतेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। इंद्रलोकेषु ये सर्पा वासुकी प्रमुखादय नमोस्तुतेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। कद्रवेयस्य ये सर्पा मातृभक्तिपरायणा नमोस्तुतेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। सत्यलोकेषु ये सर्पा वासुकीना च रक्षिता नमोस्तुतेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। मलये चैव ये सर्पाः कर्कोट प्रमुखादय नमोस्तुतेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। पृथिव्यां चैव ये सर्पा ये साकेतवासिता नमोस्तुतेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। सर्वग्रामेषु ये सर्पा वसंस्तिषु संस्थिता नमोस्तुतेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति च नमोस्तुतेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। समुद्रतीरे ये सर्पा जलवासिना नमोस्तुतेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। रसातलेषु ये सर्पा अनंतादि महाबला नमोस्तुतेभ्यः सर्पेभ्यः सुप्रीतो मम सर्वदा। यति भनिकन सर्पलाई विशेष गरेर यो स्तोत्र श्रवण गर्नाले मात्रै पनि सर्पको भय नाश हुन्छ। सज्जनवृन्द, जय श्री कृष्ण, जय श्री राधे।